नमो नारायणाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर् वेदै सांगपदक्रमोपनिषदैर्गायन्ति यमसामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। अथ श्रीमद्भगवद्गीता माहात्म्यम् श्रीपरमात्मने नमः। गीताशास्त्रमिदं पुण्यं य पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृत् गीताम्भसि स्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः। या स्वयं पद्मनाभस्य मुखपद्माद्विनिस्त्रिता भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिस्त्रितं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीतं एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। अथ अर्जुन विषाद योग नामको प्रथमोऽध्यायः आरभ्यते। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकः पाण्डवाश्चैव किम कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महिश्वासा भीमार्जुन समायुधे युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान काशीराजश्च वीर्यवान् पुरुजित कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि। तस्य संजयन् हर्षन् पुरुवृद्धः पितामह सिंहनादं विनद्योच्चै शङ्खं दद्मो प्रतापवान् ततः शङ्खश्च भैर्यश्च
पणवानक गोमुखाः सहसैवाव्यहन्यन्ता सशब्दस्तुम्लो भवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पञ्चजन्यम् हृषीकेशौ देवदत्तम् धनञ्जयः पौण्डम् दध्मो महाशङ्खम् भीमकर्मावृकोदरः अनन्तविजयम् राजा कुन्तै पुत्रो युधिष्ठिरः नकुलासह देवश्च सुघोषमणिपुष्पकौ कस्यश्च परमेश्वासः शिखण्डे च महारथः दृष्टद्युम्नो विराटश्च सात्यकेश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धात्रराष्ट्राणाम् हृदयानि व्यदारयत् नवश्च पृथिवीम् चैव तुमलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धात्रराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशम् तदा वाक्यम् इदमाहमहिपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथम् स्थापयमेच्युत यावदेतान्निरीक्षेऽहम् योद्धु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योध्यमानान् वेक्षेऽहम् य एतेऽत्र समागताः धाट्रराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुन्निते तत्रापश्य स्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखेस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय्यः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषेदन्निदमब्रवीत् अर्जुन उवाच द्विष्वेमम् स्वजनम् कृष्ण योयोत्सुम् समुपस्थितम् सेदन्ति मम गात्राणि मुखम् च परिशुष्यते वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवम् स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतैव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयम् कृष्ण न च राज्यम् सुखानि च किम् नो राज्येन गोविन्द किम् भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितम् नो राज्यम् भोगः सुखानि च त इमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रा तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किम् नु महि कृते निहत्य धाट्रराष्ट्रान्नः का प्रीतेस्य जनार्दन पापमेव श्रयेदस्मान् हत्वेतानात्ततायिनः तस्मान्नार्हा वयम् हन्तुम् धाट्रराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः स्याम माधवः यद्यपि ते न पश्यन्ते लोभोपहत चेतसः कुलक्षयकृतम् दोषम् मित्रद्रोहे च पातकम् कथम् न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतम् दोषम्
प्रपश्यद्भिर्जनार्दन कुलक्षणे प्रणश्यन्ते कुलधर्मः सनातनाः धर्मे नष्टे कुलं कृत्स्ना मधर्मो विभवत्युत अधर्मा विभवात् कृष्णा प्रदुष्यन्ते कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेया जायते वर्णसंकरः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ते पितरो येषां लुप्तपिण्डोदगक्रिया दोषे रैतै कुलघ्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतिकारं अशस्त्रं शस्त्रपाणयः धाटराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुन सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः ॐ तत्सदति श्रीमद् भगवत गीतासुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ ॐ सांख्ययोगनामक अथ द्वितीयोऽध्यायः संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणम् विषेदन्तमिदम् वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनाद्यजुष्टम् स्वर्ग्यम् अकीर्तिकरमर्जुन क्लेब्यम् मास्मगम पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वो तिष्ठ परन्तप अर्जुन उवाच कथम् भीष्ममहम् सङ्ख्ये द्रोणम् च मधुसूदन इषु मे प्रतियोत्यामे पूजार्हा परिसूदन गुरुन् हत्वा हि महानुभावा श्रेयो भोक्तुम् भेक्षमपेह लोके हत्वार्थकामास्तु गुरुन्निहैव भुञ्जीय भोगान् रुधिर प्रदिग्धान् न चेतद्वित्मा कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जजीव श्याम स्तेव स्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वाम् धर्म सम्मूढचेताः यच्छ्रेयः स्यान्निश्चितम् ब्रूहि तन्मे शिष्यस्तेऽहम् शाधि माम् त्वाम् प्रपन्नम् न हि प्रपश्यामि ममापनुद्या यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमाव सन्पत्नमृद्धम् राज्यम् सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशम् गुडाकेशापरन्तप न योत्स इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषेदन्तमिदम् वचः श्रीभगवानुवाच अशोच्यान्नन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसे गतासो न गतासुंश्च नानुशोचन्ति पण्डिताः न त्वेवाहम् जातु नासम् न त्वम् नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारम् यौवनम् जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यते
मात्रा स्पर्शास्तु कौन्तेय शीतोष्णः सुख दुःखदाः आगमापायिनो नित्या कांस्य तिक्षस्व भारत यम हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ सम दुःख सुखं धीरं सोमृतत्वाय कल्पते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टौन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशित तद्विद्धे येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हते अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युद्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभतो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूया अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनमजमव्ययम् कथं स पुरुष पार्थ कम घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयम् दह्योऽयम् अक्लेद्यो स्वस्य एव च नित्यः सर्वगतस्थाणो अचलोऽयम् सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसे अत चैनं नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसे जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसे अव्यक्तादेनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैन मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहे नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याध्ये युद्धाच्छ्रेयो न्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिन क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमम् धर्म्यम् सङ्ग्रामम् न करिष्यसि तत स्वधर्मम् कीर्तिम् हित्वा पापमवाप्स्यसि अकीर्तिम् चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणाद्दुपरतम् मन्स्यन्ते त्वाम् महारथाः येषाम् च त्वम् बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखत्तरम् नु किम् हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवम् पापमवाप्स्यसि एषा ते विहता साङ्ख्ये बुद्धिर्योगे त्विमाम् शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धम् प्रहास्यसि नेहाभिक्रमनाशौस्ते प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्
व्यवसायात्मिका बुद्धिः एकैः कुरुनन्दना बहुशाखायनन्ताश्च बुद्धो व्यवसायिनाम् यामिमां पुष्पितां वाचम् प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तेति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम् क्रियाविशेषबहुलाम् भोगेश्वर्यगतिम् प्रति भोगेश्वर्यप्रसक्तानाम् तयापहृतचेतसाम् व्यवसायात्मिकाम् बुद्धिः समाधौ न विधेयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदप्पाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भू मा ते सङ्गोस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गम् त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यौ समो भूत्वा समत्वम् योग उच्यते दूरेण ह्यवरम् कर्म बुद्धियोगा धनञ्जय बुद्धो शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातेह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजम् बुद्धियुक्ता हि फलम् त्यक्त्वा मनीषिणः जन्म बन्ध विनिर्मुक्ताः पदम् गच्छन्त्यनामयम् यदा ते मोहकलिलम् बुद्धिर्व्यतितरिष्यते तदा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितदे किम् प्रभाषेत किमासेत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखे स्वनुद्विग्नमनाः सुखे सुविगतः स्पृहः वेतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रा न विस्नेह तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टे तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् कुर्मोङ्गानेव सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवरजम् रसोऽप्यस्य परम् दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय्य पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथेने हरन्ति प्रसवम् मनः तानि सर्वाणि संयम्य युक्त आसेतमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषोपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहास्मृतिविभ्रमः स्मृतिर्भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यर्विधेयात्मा प्रसादमधिगच्छते प्रसादे सर्वदुःखानाम् हानिरस्योपजायते प्रसन्नचेतसो ह्यासो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणाम् हि चरताम् यन्मनोऽनुविधीयते तदस्य हरते प्रज्ञाम् वायुर्नावमिवाम्भसे
तस्माद् यस्य महाबाहो निग्रहेतानि सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूताने सा निशा पश्यतो मुनेः आपूर्यमाणमचल प्रतिष्ठम् समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामे विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छते एषा ब्राह्मी स्थिते पार्थ नैनाम् प्राप्य विमुह्यते स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छते ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ। अथ कर्मयोग नामको तृतीयोऽध्यायः अर्जुन उवाच जायसे चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसि वमे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् न कर्मणामनारम्भान् निष्कर्म्यम् पुरुषोऽश्नुते न च सन्न्यस्सनादेव सिद्धिम् समधिगच्छते न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत् कार्यते यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारवतेऽर्जुन कर्मेन्द्रियः कर्मयोगम् असत्तः स विशिष्यते नियतम् कुरु कर्म त्वम् कर्म ज्यायो ह्य कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयम् कर्म बन्धनः तदर्थम् कर्म कौन्तेय्य मुक्तसङ्गः समाचर सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतेः अनेन प्रसविष्यध्वा मेषवो स्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परम् भावयन्तः श्रेयः परमवाप्स्यतः इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तिस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघम् पापा ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवम् विद्धे ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतम् ब्रह्म नित्यम् यज्ञे प्रतिष्ठितम् एवम् प्रवर्तितम् चक्रम् नानुवर्तयते हयः अघायुरिन्द्रिया रामो मोघम् पार्थ सजीवते यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्यैव च सन्तुष्टः तस्य कार्यम् न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु
कश्चिदर्थव्यपाश्रयः तस्माद्दसक्तः सततम् कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तद्देवोत्तरो जनः स यत् प्रमाणम् कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि यदि ह्यहम् न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सेदेयुर्मे लोका न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामिमः प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्त चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदम् जनयेत् अज्ञानाम् कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि विद्वान्युक्ता समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्त्वमहाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्यते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दात् कृत्स्नभिन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युध्यस्वविगतज्वरः ये मे मतमिदम् नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो नु सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेत्तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशम् चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिम् यान्ति भूतानि निग्रह किम् करिष्यते इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्न वशमागच्छेत् तो ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात्मनुष्ठिरात् स्वधर्मे निधनम् श्रेयः परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापम् चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणम् धूमेनाब्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भ तथा तेनेदमावृतम् आवृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य परतर्षभ पाप्मानम् प्रजहियेनम् ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहो इन्द्रियेभ्यः परम् मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवम् बुद्धे परम् बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुम् महाबाहो कामरूपम् दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे
श्री कृष्ण अर्जुन संवादे कर्म योगो नाम तृतीयो अध्यायः श्री नारायणार्पणमस्तु। ओम अथ ज्ञान कर्म संन्यास योग नामको चतुर्थो अध्यायः प्रारभ्यते। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवेत एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेते रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानेयाम् त्वमादौ प्रोक्तवान्निते। श्री भगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद्ध परन्तप अजोऽपि सन्न व्ययात्मा भूतानां मिस्तरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन वेतरागभय क्रोधा मन्मया मामपाश्रिताः बहवो ज्ञान तपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः कांक्षन्त कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ते न मे कर्म फले स्पृहा इति मां यो विजानाते कर्मभिर्न सपद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किम कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुश्चेसो स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् तमाहो पण्डितम् बुधाः त्यक्त्वा कर्म फलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्य विप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशिर्यत्त चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल विषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यम्
ब्रह्म कर्म समाधिना देवमेवा परे यज्ञम योगिनोपर्युपासते ब्रह्माग्नावपरे यज्ञम यज्ञेनैवोपजुह्वते श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निशजुह्वते शब्दादीन् विषयानन्या इन्द्रियाग्निशजुह्वते सर्वाणिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञ योगयज्ञास्तथा परे स्वाध्याययज्ञानयज्ञाश्च यतय संचितव्रताः अपाने जुह्वते प्राणम् प्राणे पानम् तथा परे प्राणापानगते रुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणन् प्राणेषु जुह्वते सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायम् लोकस्य यज्ञस्य कुतोऽन्यत्कुरु सत्तमा एवम् बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवम् ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञापरन्तपः सर्वम् कर्माखिलम् पार्थ ज्ञाने परिसमाप्यते तद्विद्धे प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवम् यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्षस्यात्मन्यथो मये अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनम् सन्तरिष्यसे यथेधांसि समिद्धोऽग्निः भस्मसात्कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात्कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयम् योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानम् तत्परः संयतेन्द्रियः ज्ञानम् लब्ध्वा पराम् शान्तिम् अचिरेणादिगच्छते अज्ञश्चाश्रददानश्च संशयात्मा विनश्यते नायम् लोकोऽस्ति न परो न सुखम् संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञानसञ्छिन्नसंशयम् आत्मवन्तम् न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतम् रिक्तम् ज्ञानास्तिनात्मनः चित्त्वेनम् संशयम् योगम् अतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ अथ कर्मसन्न्यासयोगनामको पञ्चमो अध्यायः आरभ्यते अर्जुन उवाच सन्न्यासम् कर्मणाम् कृष्ण पुनर्योगम् च शंससि यच्छ्रेय एतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यास कर्मयोगश्च निःश्रेयः सकराबुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासे यो न द्वेष्टि न काङ्क्षते निर्द्वन्द्वो हि महाबाहो सुखम् बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथग् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थिताम् सम्यग् उभयोर्विन्दते फलम् यत् साङ्ख्ये प्राप्यते स्थानम् तद्योगैरपि गम्यते
एकम सांख्यम च योगम च यह पश्यति सपश्यते। सन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विस्तृजगन् गृह्णन् उन्मिशन् निमिशन्नपि। इन्द्रियाणिन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गम् त्यक्त्वा करोति यः। लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि। योगिनः कर्म कुर्वन्ति सङ्गम् त्यक्त्वात्मशुद्धये। युक्तः कर्मफलम् त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखम् वशे। नवद्वारे पुरे देहे नैव कुर्वन्न कारयन् न कर्तृत्वम् न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापम् न चैव सुकृतम् विभुः। अज्ञानेनावृतम् ज्ञानम् तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानम् येषाम् नाशितमात्मनः। तेषामादित्यवज्ञानम् प्रकाशयति तत्परम्। तदबुद्ध्यस्तदात्मान तन्निष्ठास्तत्परायणाः गच्छन्त्यः पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिने सुनिचैव स्वपाके च पण्डिता समदर्शिनः। इहैव तर्जित सर्गो येषाम् साम्ये स्थितम् मनः। निर्दोषम् हि समम् ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। न प्रहृष्येत् प्रियम् प्राप्य नो द्विजेत् प्राप्य चाप्रियम्। स्थिरबुद्धिरसम्मूढौ ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शे स्वसक्तात्मा विन्दयात्मनि यत्सुखम्। स ब्रह्म योगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते। आद्यवन्ता कौन्तेय न ते सुरमते बुधः। शक्नोति हैव यः सोढुम् प्राक्शरीरमिवोक्षणात्। कामक्रोधोद्भवम् वेगम् स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः। स योगी ब्रह्म निर्वाणम् ब्रह्म भूतोऽधिगच्छते। लभन्ते ब्रह्म निर्वाणम् मृषयाच्छीणकल्मषाः। छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः। कामक्रोधवियुक्तानाम् यतेनाम् यतचेतसाम् अभितो ब्रह्म निर्वाणम् वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्याश्चक्षुचैवान्तरे भ्रुवोः। प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणौ। यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः। विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः। भोक्तारम् यज्ञतपसाम् सर्वलोकमहेश्वरम्। सुहृदम् सर्वभूतानाम् ज्ञात्वा माम् शान्तिमृच्छते। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमो अध्यायः। श्रीनारायणार्पणमस्तु। हरेः ॐ।
अथ आत्मसंयम योग नामक षष्ठोऽध्यायः प्रारभ्यते। श्रीभगवानुवाच अनाश्रित कर्मफलम् कार्यम् कर्म करोति यः स संन्यासे च योगे च न निरग्निर्चाक्रियः। यम संन्यासमिति प्राहो योगम् तम् विद्धि पाण्डव न यसंन्यस्त संकल्पो योगे भवति कश्चन। आरुरुक्षोर्मुनिर्योगम् कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्यते सर्वसङ्कल्पसन्न्यासे योगारूढस्तदुच्यते। उद्धरेदात्मनात्मानम् नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धो आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मना प्रशान्तस्य परमात्मा समाहितः। शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कोटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगे समलोष्टात्मकाञ्चनः। सुहृन्मित्रार्युदासेन मध्यस्थद्विष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगे युञ्जीत सततम् आत्मानम् रहसि स्थितः। एकाकेयत चित्तात्मा निराशेरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्छ्रितम् नातिनेचम् चैलाजिनकुशोत्तरम्। तत्रैकाग्रम् मनः कृत्वा यत चित्तेन्द्रियक्रियः। उपवेश्यासने युञ्ज्यात् योगमात्मविशुद्धये। समम् कायशिरोग्रीवम् धारयन्नचलम् स्थिरः। सम्प्रेक्ष्य नास्तिकाग्रम् स्वम् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारे प्रतिष्ठितः। मनः संयम्यमच्चित्तो युक्त आसीत् मत्परः। युञ्जनेवम् सदात्मानम् योगे नियतमानसः। शान्तिम् निर्वाण परमाम् मत्संस्थामधिगच्छते। नात्यश्नतस्तु योगेस्ते न चैकान्तमनश्नतः। न चाते स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु। युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतम् चित्तम् आत्मन्येवावतिष्ठते। निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो निङ्गते सोमपास्मृता। योगिनो यत चित्तस्य युञ्जतो योगमात्मनः। यत्र परमते चित्तम् निरुद्धम् योगसेवया। यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यते। सुखमात्यन्तिकम् यत्तत् बुद्धिग्राह्यमतीन्द्रियम्। वेद्य यत्र न चैवायम् स्थितश्चलति तत्त्वतः। यम् लब्ध्वा चापरम् लाभम् मन्यते नाधिकम् ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते। तम् विद्या दुःखसंयोग वियोगम् योगसञ्जितम्। स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा। सङ्कल्प प्रभवान् कामास् त्यक्त्वा सर्वानशेषतः। मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः। शनै शनै रुपरमेत् बुद्ध्या धृतिगृहेतया। आत्मसंस्था मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरते मनश्चञ्चलमस्थिरम्। ततस्ततो नियम्येतत् आत्मन्येव वशम् नयेत्। प्रशान्तमनसंह्येनम्
योगिनम सुखमुत्तमम् उपेते शांतरजसम् ब्रह्मभूतम कल्मषम् युञ्जनेवं सदात्मानम् योगे विगत कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानम् सर्वभूतानि चात्मने एक्षते योग युक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यते तस्याहं न प्रणश्यामि स च मे न प्रणश्यते सर्वभूतस्थितं यो मां भजत्येकत्वमस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोप्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढम् तस्याहं निग्रहं मन्ये वायौरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयते श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छते कच्चिन्नोभय विभ्रष्टश्चिन्ना ब्रह्मेव नश्यते अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथे एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्या संशयस्यास्य छेत्ता न युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् काश्चित् दुर्गतिं तात गच्छते प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतिः समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽपि जायते अथवा योगिनामेव कुले भवति धीमताम् एतत्ते दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगम् लभते पूर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतन्मानस्तु योगे संशुद्ध किल्बिषः अनेक जन्म संसिद्ध ततो याति परां गतिम् तपस्तिभ्योऽधिको योगे ज्ञानिभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगे तस्माद् योगे भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तत्तमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ अथ ज्ञान विज्ञान योग नामको सप्तमो अध्यायः आरभ्यते श्रीभगवानुवाच मय्यासक्त मनः पार्थ योगं युञ्जन्मदाश्रयः असंचयं समग्रं मां यथा ज्ञास्यसि तच्छृणौ ज्ञानं तेऽहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भून्योन्या ज्ञातव्यम् अवशिष्यते
मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेति तत्त्वतः भूमिरापौ नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीव भूता महाबाहो ययेदं धार्यते जगत् एतद्योनि निभूतानि सर्वाण्यत्युपधारय अहं कृष्णस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगण इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु